सूर्याष्टोत्तरशतनामस्तोत्रम् ध्यानं ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारे हिरण्मयवपुर्धृतशङ्खचक्रः। धौम्य उवाच सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खंवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैवरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धन तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरोस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वभूतनिषेवितः। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वर्तरिर्धूम्रकेतु रादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं। सूर्योदये यः सुसमाहितः पठेत् सपुत्रदारां धनरत्नसञ्चयान्। लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान्। इमं स्तं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारे हिरण्मयवपुर्धृतशङ्खचक्रः। धौम्य उवाच सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खंवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैवरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धन तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च
क्षपायामस्तथा क्षणः संवत्सरकरोस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वर्तरिर्धूम्रकेतु रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् सपुत्रदारां धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्।